श्रीसूर्य अष्टोत्तरशसनामस्तोत्रम् अरुणाय शरण्याय करुणारस सिन्धवे असमानबलायात्तरक्षकाय नमो नमः आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलग्नाय अनन्ताय नमो नमः यिनाय विश्वरूपाय विध्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय के नमः ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय के नमः उज्ज्वलायोऽग्ररूपाय ऊर्ध्वगाय विवस्तुते उद्यत्किरणजालाय किरणजालाय ऋषीकेशाय ते नमः ऊर्जस्वलाय वीराय निर्जयाय जयाय च ऊर्ध्वयाभावरूपयुक्तसारथये नमः ऋषिवन्द्याय रुग्धन्त्रे वृक्षचक्रचराय च ऋदुस्वभावचित्ताय नित्यस्तुत्यायते नमः रूपा वृक्षाधिनाथमित्राय पुष्कराक्षाय ते नमः लुप्तदन्ताय शान्ताय कान्तिदायघमाय च कनत्कनकभूषाय खद्योताय नमो नमः लूनिताखिलदैत्याय सत्यानन्दस्वरूपिणे अपवर्गप्रदायार्थशरण्याय नमो नमः एकाकिने भगवते सृष्टिश्चित्यन्तकारिणे गुणात्मने गृणिभृते बृहते ब्रह्मणे नमः ऐश्वर्यदाय शर्वाय हरिदस्माय शौरये दश दिक्सम्प्रकाशाय भक्तवस्याय ते नमः गोजस्तराय जयिने जगदानन्दहेतवे जन्ममृत्युजराज्याभिवर्जिताय नमो नमः औन्नत्यपदसञ्चाररथस्थायात्मरूपिणे वल्लभाय नमो नमः अन्तर्बहिप्रकाशाय अचिञ्चायात्मरूपिणे अच्युताय सुरेशाय परस्मै ज्योतिषे नमः अहस्कराय रमये हरये परमात्मने तरुणाय वरेण्याय ग्रहाणाम् पतये नमः ॐ नमो भास्करायादिमध्यान्तरहिताय च सौख्यप्रदाय सकलजगदाम् पतये नमः नमः सूर्याय कमले नमो नारायणाय च नमो नमः परेशाय तेजोरूपाय ते नमः ॐ श्रीं हिरण्यगर्भाय ॐ श्रीम् सम्वत्कराय च ॐ ऐम् विस्वार्थदायास्तु प्रसन्नाय नमो नमः श्रीमते श्रेयसे भक्तकोटिसौक्षप्रदायिने निथिरागमवेद्याय नित्यानन्दाय ते नमः यो मानवः सन्ततमर्कमत्ययम् पठेत् प्रभाते विमलेन चेतसा इमानि नामानि च तस्य पुण्यम् आयुर्ध्वनम् धान्यमुपैति नित्यम् इमम् स्तरम् देववरस्य कीर्तयेत् ोऽयम् सुमनाः समाहितः समुच्यते शो लभेत सर्वान् मनसो यथेक्षितान् इति श्रीमदधर्वणरहस्ये सूर्याष्टोत्तरशतनामस्तोत्रम्